प्रथम अध्याय आयुष्काम्य अध्याय। रागादिरोगान् सततानुशक्तान् अशेषकाय प्रसृतान् शेषान् औत्सुक्यमोहारतिदान् जगान यो पूर्ववैद्याय नमोऽस्तु तस्मै। अर्थात आयुष्काम्यम् अध्यायं व्याख्यास्यामः। इतिह स्माहो रात्रयादयो महर्षयः। आयुः कामयमानेन धर्मार्थसुखसाधनम् आयुर्वेदोपदेशेषु विधेयः परमादरः। ब्रह्मा स्मृत्वायुषो वेदं प्रजापतिमतिग्रहत् सोऽश्विनौ तौ सहस्राक्षं सौत्रीपुत्रादिकान् मुनीन् तेऽग्निवेशादिकांस्ते तु पृथक् तन्त्राणि तेणिरे तेभ्योऽति विप्रकीर्णेभ्यः प्रायः सारतरोच्चयः क्रियतेष्टाङ्गहृदयं नातिसंक्षेपविस्तरम् कायबालग्रहोर्ध्वाङ्गं शल्यदंष्ट्राजरावृषान् अष्टावङ्गानि तस्याहुः चिकित्सायेषु संश्रिता वायुः पित्तं कफश्चेति त्रयो दोषाः समासतः विकृता देहं घ्नन्ति ते वर्तयन्ति च ते व्यापिनोऽपि हन्नाभ्यो अधो मध्योर्ध्वसंश्रयाः वयोः रात्रिभुक्तानां तेन्तमध्यादिगः क्रमात् तेर्भवेद्विषस्तीक्ष्णो मन्दश्चाग्निसमैः समः कोष्ठः क्रूरो मृदुर्मध्यो मध्यः स्यात्तैः समैरपि शुक्रार्तवस्ते जन्मादौ विषेणेव विषिक्रिमेः तेषु तिस्रः प्रकृतयो हीनमध्योत्तमः पृथक् समधातुः समस्तासु श्रेष्ठा निन्दा द्विदोषजा तत्र रुक्ष लघु शीत खर सूक्ष्मश्चलो नीला पित्तं सस्नेह तीक्ष्णोष्णं लघु विस्त्रं सरं द्रवं स्निग्ध शीत गुरुर्मन्दः श्लक्ष्णो मृत्स्नः स्थिरः कफः संसर्ग सन्निपातश्च तद्वित्रिक्षयकोपतः रसाशृङ्ग्यांसमेदोऽस्ति मज्जा शुक्राणि धातवः सप्तदुःश्यामलामुत्र शकृत्स्वेदादयोऽपि च वृद्धि समानैः सर्वेषां विपरीतैर्विपर्ययः रसाः स्वाद्वं ललवण तिक्त उष्ण कषायकाः षड्द्रव्यम् आश्रितास्ते च यथा पूर्वं बलावहा तत्राद्यामारुतं घ्नन्ति त्रयस्तिक्तादयः कफं कषाय तिक्तमधुरा पित्तमन्ये तु कुर्वते शमनं कोपनं स्वस्थ हितं द्रव्यम् इति त्रिधा उष्णशीत गुणोत्कर्ष तत्र वीर्यं द्विधा स्मृतं त्रिधा विपाको द्रव्यस्य स्वाद्वम्ल कटुकात्मकाः गुरुमन्द हिमस्निग्ध श्लक्ष्ण सान्द्र मृदुस्थिरः गुणाः ससूक्ष्मविशदा विंशतिः स विपर्ययः कालार्थकर्मणां योगो हीनमिथ्यातिमात्रकः सम्यक् योगश्च विज्ञेयो रोगारोगैककारणं रोगस्तु दोषवैषम्यं दोषसाम्यम् अरोगता निजगन्तुविभागेन तत्र रोगाद्विधा स्मृताः तेषां कायमनोभेदात् अधिष्ठानम् अपि द्विधा रजस्तमश्च मनसौ द्वौ च दोषावृदारुतौ दर्शनस्पर्शनप्रश्नैः परीक्षेत च रोगिणां रोगं निदानप्राग्रूप लक्षण उपशय आप्तिभिः भूमिदेहप्रदेशेन देशमाहुरिह द्विधा जाङ्गलं वातभूयिष्ठम् आनुपं तु कफोल्बणं साधारणं सममलं त्रिधा भूदेशमादिशेत् क्षणादिर्व्याध्यवस्था च
कालो भेषज योगकृत् शोधनं शमनं चेति समासादौषधं द्विधा शरीरजाणां दोषाणां क्रमेण परमौषधं बस्तिर्विरेको वमनं तथा तैलं घृतं मधु धीधैर्यात्मादिविज्ञानं मनोदोषौषधं परम् विषग्द्रव्याण्युपस्थाता रोगी पादचतुष्टयं चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणं दक्षस्तीर्थात्तशास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं सम्पन्नं योग्यमौषधम् अणुरक्तः शुचिर्दक्षो बुद्धिमानः परिचारकः आढ्यो रोगीभिषग्वश्यो ज्ञापकः सत्त्ववानपि साध्यो साध्य इति व्याधिर्द्विधातौ तु पुनर्द्विधा सुसाध्यः कृच्छ्रसाध्यश्याप्यो यश्चाणुपक्रमः सर्वौषधक्षमे देहे युनः पुंसो चितात्मनः अमर्म गोल्पहेत्वग्र रूपरूपोऽनुपद्रवः अतुल्यदुष्यदेशर्तु प्रकृतिपादसम्पदि ग्रहेष्वणुगुणेष्वेक दोषमार्गो नवः सुखः शस्त्रादिसाधनः कृच्छ्र सङ्करे च ततो गदः शेषत्वादायुषो याप्य पथ्याभ्यासाद्विपर्यये अनुपक्रम एव स्यास्तितोऽन्त्यं विपर्यये औत्सुक्यमोहारतिकृत् दृष्टरिष्टोक्षणाशनः त्यजेदार्तं भिषग्भूपैर्दिष्टं तेषां द्विषं हीनोपकरणं व्यग्रं विधेयं गतायुषं चण्डं शोकातुरं भीरुं कृतघ्नं वैद्यमानिनं तन्त्रस्यास्य परं चातो वक्ष्यते ध्यायसङ्ग्रहः आयुष्कामदिनर्त्विहा रोगानुत्पादनद्रवः अन्नज्ञानान्नसंरक्षा मात्राद्रव्यरसाश्रयः दोषादिज्ञानतद्भेद तच्चिकित्सात्युपक्रमः शुद्ध्यादिस्नेहनस्वेद रेखास्थापननावनं धूमगण्डूषदृक्सेक तृप्तियन्त्रकशस्त्रकं सीराविधिशल्यविधिः शस्त्रक्षारग्निकर्मिकौ सूत्रस्थानमियेध्याय स्त्रिंशत् शारीरमुच्यते गर्भावक्रान्तितद्व्यापदङ्गं मर्म विभागिकं विकृतिर्तु तजं षष्ठं निदानं सार्वरोगिकं ज्वरासृक्श्वासयक्ष्मादि मदाद्यर्शोऽतिसारिणां मूत्राघातप्रमेहानां विद्रग्ध्याद्युदरस्य च पाण्डुकुष्ठानिलार्ताणां वातास्त्रस्य च 16 चिकित्सितं ज्वरे रक्ते कासे श्वासे च यक्ष्मिणी वमौ मदात्ययीर्षस्सु विषिद्वौ च मुत्रिते विद्रदो गुल्मजठर पाण्डुशोफ विसर्पशु कुष्ठश्वित्राणिलव्याधि वातास्तेषु चिकित्सितं 22 कल्पसिद्धिरतः परं कल्पो वमेर्विरेकस्य तत्सिद्धिर्बस्ति कल्पना सिद्धिर्वत्स्यापदा षष्ठो द्रव्यकल्प अतुत्तरं बालोपचारे तद्व्याधौ तद्ग्रहे 2 च भूतगे उन्मादेत स्मृतिभ्रंशे 2 वत्स्मरसु सन्धिषु दृक्तमूलिङ्गनाशेषु 3 2 च सर्वगे कर्णनासामुखशिरो व्रणे भङ्गे भगन्धरे ग्रन्थ्यादौ क्षुद्ररोगेषु ग्रह्यरोगे पृथग्द्वयं विषे भुजङ्गे कीटेषु मूषकेषु रसायने 44 अध्यायो बीजपोषणः इत्यध्याय 120 षड्भिः स्थानैरुदीरितम् इति श्रीवैद्यपतिसिंह गुप्तसूनुवाग्भटविरचितायाम् अष्टाङ्गहृदयं संहितायाम् आयुष्कामियो नाम प्रथमोऽध्यायः।